श्री गणेशाय नमः। अथ श्री लक्ष्मीनारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री विष्णु अष्टकम्। ब्रह्मन् अपारे संसारे रागादिव्याप्तमानसः शब्दादिलुब्धपुरुषः किं कुर्वन्नावसीदति। श्रीशौनक उवाच स्वे महिम्नि स्थितं देवम् अप्रमेयमजं विभुं शोकमोहविनिर्मुक्तं विष्णुं ध्यायन्न सीदति। प्रमाणमतिगं ब्रह्म वेदान्तेषु प्रकाशितम् आद्यं पुरुषमीशानं विष्णुं ध्यायन्न सीदति। अमृतं साधनं साध्यं यं पश्यन्ति मनीषिणः गेयाख्यं परमात्मानं विष्णुं ध्यायन्न सीदति। अशनाद्यैरसंस्पृष्टं सेवितं योगिभिः सदा सर्वदोषविनिर्मुक्तं विष्णुं ध्यायन्न सीदति। क्षराक्षरविनिर्मुक्तं जन्ममृत्युविवर्जितम् अभयं सत्यसङ्कल्पं विष्णुं ध्यायन्न सीदति। अतुल्यसखधर्माणं व्योमदेहं सनातनं धर्माधर्मविनिर्मुक्तं विष्णुं ध्यायन्न सीदति। व्यासाद्यैर्मुनिभिः सिद्धैः ध्यानयोगपरायणैः अर्चितं भावकुसुमैः विष्णुं ध्यायन्न सीदति। विष्णुवष्टकमिदं पुण्यं योगिनां प्रीतिवर्धनं यः पठेत् परया प्रीत्या स गच्छेद् विष्णुसाम्यताम्। एतत् पुण्यं पापहरं धन्यं दुःस्वप्ननाशनं पठतां शृण्वतां चैव विष्णोर्माहात्म्यमुत्तमम्। अथ श्री गुरु अष्टकम्। अज्ञाननाशकं वन्द्यं पूज्यपादसरोरुहं मोक्षदं ज्ञानदातारं
प्रणमामि गुरुं परं संसारसागरात् शीघ्रम् उद्धर्तुम् आगतं प्रभुं शिष्याय ज्ञानदं पूज्यं प्रणमामि गुरुं परं कैवल्यज्ञानमूर्तिश्च तत्त्वमस्यादिवाक्यदं मोक्षार्थपरमाधारं प्रणमामि गुरुं परम् आज्ञाचक्रे स्थितं नित्यं द्विदलं रक्तवर्णकं द्व्यक्षरं हंसरूपाख्यं प्रणमामि गुरुं परं ब्रह्मा विष्णुश्च रुद्रश्च गुरुरेव न संशयः सच्चिदानन्दरूपं त्वां प्रणमामि गुरुं परम् असाररूपसंसारात् उद्धृत्य परमं पदं तत्त्वदं ब्रह्मरूपं त्वां प्रणमामि गुरुं परं कुलालचक्रवन्नित्यं भ्रमन्ति च सदा जनाः नौरिवतारकं तेषां प्रणमामि गुरुं परं हे गुरो परमानन्द परमं पददर्शनं कर्तुमिच्छामि तत्त्वज्ञ प्रणमामि गुरुं परं गुरुवष्टकमिदं स्तोत्रं ये पठन्ति नरः सदा ते नराः गुरुशिक्षातः गच्छन्ति परमं पदम्। अथ श्री जगन्नाथ कवचम्। विन्यस्य व्यापकं सर्वैर्न्यासं कुर्यात् समाहितः प्राणायामत्रयं कुर्यान् मूलेन पञ्चविंशतिं बध्नीयात् कवचं दिव्यं सर्वपापापनोदनं पूर्वे मां पातु गोविन्दो वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु ऋषिकेशस्तथोत्तरे आग्नेयां नरसिंहस्तु नैररित्यां मधुसूदनः वायव्यां श्रीधरः पातु ऐशान्यां च गदाधरः ऊर्ध्वं त्रिविक्रमः पातु अधो वाराहरूपधृक् सर्वत्र पातु मां देवः शङ्खचक्रगदाधरः नारायणो मनः पातु चैतन्यं गरुडध्वजः पातु मे बुद्ध्यहङ्कारौ त्रिगुणात्मा जनार्दनः इन्द्रियाणि सदा पातु दैत्यवर्गनिकृन्तनः एवं बद्ध्वा च कवचं निष्पापो जायते पुमान् षोडशैरुपचारैश्च मनसा कल्पितैर्नरः श्रीनारायणार्पणमस्तु। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युताम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितां
अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री विष्णु अष्टकम्। ब्रह्मन् अपारे संसारे रागादिव्याप्तमानसः शब्दादिलुब्धपुरुषः किं कुर्वन्नावसीदति। श्रीशौनक उवाच स्वे महिम्नि स्थितं देवम् अप्रमेयमजं विभुं शोकमोहविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। प्रमाणमतिगं ब्रह्म वेदान्तेषु प्रकाशितम् आद्यं पुरुषमीशानं विष्णुं ध्यायन्नसीदति। अमृतं साधनं साध्यं यं पश्यन्ति मनीषिणः ज्ञेयाख्यं परमात्मानं विष्णुं ध्यायन्नसीदति। अशनाद्यैरसंस्पृष्टं सेवितं योगिभिः सदा सर्वदोषविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। क्षराक्षरविनिर्मुक्तं जन्ममृत्युविवर्जितम् अभयं सत्यसङ्कल्पं विष्णुं ध्यायन्नसीदति। अतुल्यसखधर्माणं व्योमदेहं सनातनं धर्माधर्मविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। व्यासाद्यैर्मुनिभिः सिद्धैः ध्यानयोगपरायणैः अर्चितं भावकुसुमैः विष्णुं ध्यायन्नसीदति। विष्णुवष्टकमिदं पुण्यं योगिनां प्रीतिवर्धनं यः पठेत् परया प्रीत्या स गच्छेद् विष्णुसाम्यताम्। एतत् पुण्यं पापहरं धन्यं दुःस्वप्ननाशनं पठतां शृण्वतां चैव विष्णोर्माहात्म्यमुत्तमम्। अथ श्री गुरु अष्टकम्। अज्ञाननाशकं वन्द्यं पूज्यपादसरोरुहं मोक्षदं ज्ञानदातारं प्रणमामि गुरुं परं। संसारसागरात् शीघ्रम् उद्धर्तुम् आगतं प्रभुं शिष्याय ज्ञानदं पूज्यं प्रणमामि गुरुं परं। कैवल्यज्ञानमूर्तिश्च तत्त्वमस्यादिवाक्यदं मोक्षार्थपरमाधारं प्रणमामि गुरुं परम्। आज्ञाचक्रे स्थितं नित्यं द्विदलं रक्तवर्णकं द्व्यक्षरं हंसरूपाख्यं प्रणमामि गुरुं परम्। ब्रह्मा विष्णुश्च रुद्रश्च गुरुरेव न संशयः सच्चिदानन्दरूपं त्वां प्रणमामि गुरुं परम्। असाररूपसंसारात् उद्धृत्य परमं पदं तत्त्वदं ब्रह्मरूपं त्वां प्रणमामि गुरुं परम्। कुलालचक्रवन्नित्यं भ्रमन्ति च सदा जनाः नौरिवतारकं तेषां प्रणमामि गुरुं परम्। हे गुरो परमानन्द परमं पददर्शनं कर्तुमिच्छामि तत्त्वज्ञ प्रणमामि गुरुं परम्। गुरुवष्टकमिदं स्तोत्रं ये पठन्ति नरः सदा ते नराः गुरुशिक्षातः गच्छन्ति परमं पदम्।
अथ श्री जगन्नाथ कवचम्। विन्यस्य व्यापकं सर्वैर्न्यासं कुर्यात् समाहितः। प्राणायामत्रयं कुर्यान् मूलेन पञ्चविंशतिं। बध्नीयात् कवचं दिव्यं सर्वपापापनोदनम्। पूर्वे मां पातु गोविन्दो वारिजाक्षस्तु दक्षिणे। प्रद्युम्नः पश्चिमे पातु ऋषिकेशस्तथोत्तरे। आग्नेयां नरसिंहस्तु नैरृत्यां मधुसूदनः। वायव्यां श्रीधरः पातु ऐशान्यां च गदाधरः। ऊर्ध्वं त्रिविक्रमः पातु अधो वाराहरूपधृक्। सर्वत्र पातु मां देवः शङ्खचक्रगदाधरः। नारायणो मनः पातु चैतन्यं गरुडध्वजः। पातु मे बुद्ध्यहङ्कारौ त्रिगुणात्मा जनार्दनः। इन्द्रियाणि सदा पातु दैत्यवर्गनिकृन्तनः। एवं बद्ध्वा च कवचं निष्पापो जायते पुमान्। षोडशैरुपचारैश्च मनसा कल्पितैर्नरः। श्रीनारायणार्पणमस्तु। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम्। अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री विष्णु अष्टकम्। ब्रह्मन् अपारे संसारे रागादिव्याप्तमानसः शब्दादिलुब्धपुरुषः किं कुर्वन्नावसीदति। श्रीशौनक उवाच। स्वे महिम्नि स्थितं देवम् अप्रमेयमजं विभुं। शोकमोहविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। प्रमाणमतिगं ब्रह्म वेदान्तेषु प्रकाशितम्। आद्यं पुरुषमीशानं विष्णुं ध्यायन्नसीदति। अमृतं साधनं साध्यं यं पश्यन्ति मनीषिणः। ज्ञेयाख्यं परमात्मानं विष्णुं ध्यायन्नसीदति। अशनाद्यैरसंस्पृष्टं सेवितं योगिभिः सदा
सर्वदोषविनिर्मुक्तं विष्णुं ध्यायन्नोषीदति क्षराक्षरविनिर्मुक्तं जन्ममृत्युविवर्जितम् अभयं सत्यसङ्कल्पं विष्णुं ध्यायन्नोषीदति अतुल्यसखधर्माणं व्योमदेहं सनातनं धर्माधर्मविनिर्मुक्तं विष्णुं ध्यायन्नोषीदति व्यासाद्यैर्मुनिभिः सिद्धैः ध्यानयोगपरायणैः अर्चितं भावकुसुमैः विष्णुं ध्यायन्नोषीदति विष्णुवष्टकमिदं पुण्यं योगिनां प्रीतिवर्धनं यः पठेत् परया प्रीत्या स गच्छेद् विष्णुसाम्यताम् एतत् पुण्यं पापहरं धन्यं दुःस्वप्ननाशनं पठतां शृण्वतां चैव विष्णोर्माहात्म्यमुत्तमम्। अथ श्री गुरु अष्टकम्। अज्ञाननाशकं वन्द्यं पूज्यपादसरोरुहं मोक्षदं ज्ञानदातारं प्रणमामि गुरुं परं संसारसागरात् शीघ्रम् उद्धर्तुम् आगतं प्रभुं शिष्याय ज्ञानदं पूज्यं प्रणमामि गुरुं परं कैवल्यज्ञानमूर्तिश्च तत्त्वमस्यादिवाक्यदं मोक्षार्थपरमाधारं प्रणमामि गुरुं परम् आज्ञाचक्रे स्थितं नित्यं द्विदलं रक्तवर्णकं द्व्यक्षरं हंसरूपाख्यं प्रणमामि गुरुं परं ब्रह्मा विष्णुश्च रुद्रश्च गुरुरेव न संशयः सच्चिदानन्दरूपं त्वां प्रणमामि गुरुं परम् असाररूपसंसारात् उद्धृत्य परमं पदं तत्त्वदं ब्रह्मरूपं त्वां प्रणमामि गुरुं परम् कुलालचक्रवन्नित्यं भ्रमन्ति च सदा जनाः नौरिवतारकं तेषां प्रणमामि गुरुं परम् हे गुरो परमानन्द परमं पददर्शनं कर्तुमिच्छामि तत्त्वज्ञ प्रणमामि गुरुं परम् गुरुवष्टकमिदं स्तोत्रं ये पठन्ति नरः सदा ते नराः गुरुशिक्षातः गच्छन्ति परमं पदम्। अथ श्री जगन्नाथ कवचम्। विन्यस्य व्यापकं सर्वैर्न्यासं कुर्यात् समाहितः प्राणायामत्रयं कुर्यान् मूलेन पञ्चविंशतिं बध्नीयात् कवचं दिव्यं सर्वपापापनोदनं पूर्वे मां पातु गोविन्दो वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु ऋषिकेशस्तथोत्तरे आग्नेयां नरसिंहस्तु नैररित्यां मधुसूदनः वायव्यां श्रीधरः पातु ऐशान्यां च गदाधरः ऊर्ध्वं त्रिविक्रमः पातु अधो वाराहरूपधृक् सर्वत्र पातु मां देवः शङ्खचक्रगदाधरः नारायणो मनः पातु चैतन्यं गरुडध्वजः पातु मे बुद्ध्यहङ्कारौ त्रिगुणात्मा जनार्दनः इन्द्रियाणि सदा पातु दैत्यवर्गनिकृन्तनः एवं बद्ध्वा च कवचं निष्पापो जायते पुमान् षोडशैरुपचारैश्च मनसा कल्पितैर्नरः
श्रीनारायणार्पणमस्तु। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री विष्णु अष्टकम्। ब्रह्मन् अपारे संसारे रागादिव्याप्तमानसः शब्दादिलुब्धपुरुषः किं कुर्वन्नावसीदति। श्रीशौनक उवाच स्वे महिम्नि स्थितं देवम् अप्रमेयमजं विभुं शोकमोहविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। प्रमाणमतिगं ब्रह्म वेदान्तेषु प्रकाशितम् आद्यं पुरुषमीशानं विष्णुं ध्यायन्नसीदति। अमृतं साधनं साध्यं यं पश्यन्ति मनीषिणः ज्ञेयाख्यं परमात्मानं विष्णुं ध्यायन्नसीदति। अशनाद्यैरसंस्पृष्टं सेवितं योगिभिः सदा सर्वदोषविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। क्षराक्षरविनिर्मुक्तं जन्ममृत्युविवर्जितम् अभयं सत्यसङ्कल्पं विष्णुं ध्यायन्नसीदति। अतुल्यसखधर्माणं व्योमदेहं सनातनं धर्माधर्मविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। व्यासाद्यैर्मुनिभिः सिद्धैः ध्यानयोगपरायणैः अर्चितं भावकुसुमैः विष्णुं ध्यायन्नसीदति। विष्णुवष्टकमिदं पुण्यं योगिनां प्रीतिवर्धनं यः पठेत् परया प्रीत्या स गच्छेद् विष्णुसाम्यताम्। एतत् पुण्यं पापहरं धन्यं दुःस्वप्ननाशनं पठतां शृण्वतां चैव विष्णोर्माहात्म्यमुत्तमम्। अथ श्री गुरु अष्टकम्। अज्ञाननाशकं वन्द्यं पूज्यपादसरोरुहं मोक्षदं ज्ञानदातारं
प्रणमामि गुरुं परं संसारसागरात् शीघ्रम् उद्धर्तुम् आगतं प्रभुं शिष्याय ज्ञानदं पूज्यं प्रणमामि गुरुं परं कैवल्यज्ञानमूर्तिश्च तत्त्वमस्यादिवाक्यदम् मोक्षार्थपरमाधारं प्रणमामि गुरुं परम् आज्ञाचक्रे स्थितं नित्यं द्विदलं रक्तवर्णकं द्व्यक्षरं हंसरूपाख्यं प्रणमामि गुरुं परं ब्रह्मा विष्णुश्च रुद्रश्च गुरुरेव न संशयः सच्चिदानन्दरूपं त्वां प्रणमामि गुरुं परम् असाररूपसंसारात् उद्धृत्य परमं पदं तत्त्वदं ब्रह्मरूपं त्वां प्रणमामि गुरुं परं कुलालचक्रवन्नित्यं भ्रमन्ति च सदा जनाः नौरिवतारकं तेषां प्रणमामि गुरुं परं हे गुरो परमानन्द परमं पददर्शनं कर्तुमिच्छामि तत्त्वज्ञ प्रणमामि गुरुं परं गुरुवष्टकमिदं स्तोत्रं ये पठन्ति नरः सदा ते नराः गुरुशिक्षातः गच्छन्ति परमं पदम्। अथ श्री जगन्नाथ कवचम् विन्यस्य व्यापकं सर्वैर्न्यासं कुर्यात् समाहितः प्राणायामत्रयं कुर्यान् मूलेन पञ्चविंशतिं बध्नीयात् कवचं दिव्यं सर्वपापापनोदनं पूर्वे मां पातु गोविन्दो वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु ऋषिकेशस्तथोत्तरे आग्नेयां नरसिंहस्तु नैररित्यां मधुसूदनः वायव्यां श्रीधरः पातु ऐशान्यां च गदाधरः ऊर्ध्वं त्रिविक्रमः पातु अधो वाराहरूपधृक् सर्वत्र पातु मां देवः शङ्खचक्रगदाधरः नारायणो मनः पातु चैतन्यं गरुडध्वजः पातु मे बुद्ध्यहङ्कारौ त्रिगुणात्मा जनार्दनः इन्द्रियाणि सदा पातु दैत्यवर्गनिकृन्तनः एवं बद्ध्वा च कवचं निष्पापो जायते पुमान् षोडशैरुपचारैश्च मनसा कल्पितैर्नरः श्रीनारायणार्पणमस्तु। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितां
अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री विष्णु अष्टकम्। ब्रह्मन् अपारे संसारे रागादिव्याप्तमानसः शब्दादिलुब्धपुरुषः किं कुर्वन्नावसीदति। श्रीशौनक उवाच स्वे महिम्नि स्थितं देवम् अप्रमेयमजं विभुम् शोकमोहविनिर्मुक्तं विष्णुं ध्यायन्न सीदति। प्रमाणमतिगं ब्रह्म वेदान्तेषु प्रकाशितम् आद्यं पुरुषमीशानं विष्णुं ध्यायन्न सीदति। अमृतं साधनं साध्यं यं पश्यन्ति मनीषिणः ज्ञेयाख्यं परमात्मानं विष्णुं ध्यायन्न सीदति। अशनाद्यैरसंस्पृष्टं सेवितं योगिभिः सदा सर्वदोषविनिर्मुक्तं विष्णुं ध्यायन्न सीदति। क्षराक्षरविनिर्मुक्तं जन्ममृत्युविवर्जितम् अभयं सत्यसङ्कल्पं विष्णुं ध्यायन्न सीदति। अतुल्यसखधर्माणं व्योमदेहं सनातनं धर्माधर्मविनिर्मुक्तं विष्णुं ध्यायन्न सीदति। व्यासाद्यैर्मुनिभिः सिद्धैः ध्यानयोगपरायणैः अर्चितं भावकुसुमैः विष्णुं ध्यायन्न सीदति। विष्णुवष्टकमिदं पुण्यं योगिनां प्रीतिवर्धनं यः पठेत् परया प्रीत्या स गच्छेद् विष्णुसाम्यताम्। एतत् पुण्यं पापहरं धन्यं दुःस्वप्ननाशनं पठतां शृण्वतां चैव विष्णोर्माहात्म्यमुत्तमम्। अथ श्री गुरु अष्टकम्। अज्ञाननाशकं वन्द्यं पूज्यपादसरोरुहं मोक्षदं ज्ञानदातारं प्रणमामि गुरुं परं। संसारसागरात् शीघ्रम् उद्धर्तुम् आगतं प्रभुं शिष्याय ज्ञानदं पूज्यं प्रणमामि गुरुं परं। कैवल्यज्ञानमूर्तिश्च तत्त्वमस्यादिवाक्यदं मोक्षार्थपरमाधारं प्रणमामि गुरुं परम्। आज्ञाचक्रे स्थितं नित्यं द्विदलं रक्तवर्णकं द्व्यक्षरं हंसरूपाख्यं प्रणमामि गुरुं परम्। ब्रह्मा विष्णुश्च रुद्रश्च गुरुरेव न संशयः सच्चिदानन्दरूपं त्वां प्रणमामि गुरुं परम्। असाररूपसंसारात् उद्धृत्य परमं पदं तत्त्वदं ब्रह्मरूपं त्वां प्रणमामि गुरुं परम्। कुलालचक्रवन्नित्यं भ्रमन्ति च सदा जनाः नौरिवतारकं तेषां प्रणमामि गुरुं परम्। हे गुरो परमानन्द परमं पददर्शनं कर्तुमिच्छामि तत्त्वज्ञ प्रणमामि गुरुं परम्। गुरुवष्टकमिदं स्तोत्रं ये पठन्ति नरः सदा ते नराः गुरुशिक्षातः गच्छन्ति परमं पदम्।
अथ श्री जगन्नाथ कवचम्। विन्यस्य व्यापकं सर्वैर्न्यासं कुर्यात् समाहितः। प्राणायामत्रयं कुर्यान् मूलेन पञ्चविंशतिं। बध्नीयात् कवचं दिव्यं सर्वपापापनोदनं। पूर्वे मां पातु गोविन्दो वारिजाक्षस्तु दक्षिणे। प्रद्युम्नः पश्चिमे पातु ऋषिकेशस्तथोत्तरे। आग्नेयां नरसिंहस्तु नैरृत्यां मधुसूदनः। वायव्यां श्रीधरः पातु ऐशान्यां च गदाधरः। ऊर्ध्वं त्रिविक्रमः पातु अधो वाराहरूपधृक्। सर्वत्र पातु मां देवः शङ्खचक्रगदाधरः। नारायणो मनः पातु चैतन्यं गरुडध्वजः। पातु मे बुद्ध्यहङ्कारौ त्रिगुणात्मा जनार्दनः। इन्द्रियाणि सदा पातु दैत्यवर्गनिकृन्तनः। एवं बद्ध्वा च कवचं निष्पापो जायते पुमान्। षोडशैरुपचारैश्च मनसा कल्पितैर्नरः। श्रीनारायणार्पणमस्तु। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम्। अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्तिगम्यं सर्वगुणाकरम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम्। अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री विष्णु अष्टकम्। ब्रह्मन् अपारे संसारे रागादिव्याप्तमानसः शब्दादिलुब्धपुरुषः किं कुर्वन्नावसीदति। श्रीशौनक उवाच स्वे महिम्नि स्थितं देवम् अप्रमेयमजं विभुं। शोकमोहविनिर्मुक्तं विष्णुं ध्यायन्न सीदति। प्रमाणमतिगं ब्रह्म वेदान्तेषु प्रकाशितम्। आद्यं पुरुषमीशानं विष्णुं ध्यायन्न सीदति। अमृतं साधनं साध्यं यं पश्यन्ति मनीषिणः। गेयाख्यं परमात्मानं विष्णुं ध्यायन्न सीदति। अशनाद्यैरसंस्पृष्टं सेवितं योगिभिः सदा
सर्वदोषविनिर्मुक्तं विष्णुं ध्यायन्नो सीदति। क्षराक्षरविनिर्मुक्तं जन्ममृत्युविवर्जितम् अभयं सत्यसङ्कल्पं विष्णुं ध्यायन्नो सीदति। अतुल्यसखधर्माणं व्योमदेहं सनातनं धर्माधर्मविनिर्मुक्तं विष्णुं ध्यायन्नो सीदति। व्यासाद्यैर्मुनिभिः सिद्धैः ध्यानयोगपरायणैः अर्चितं भावकुसुमैः विष्णुं ध्यायन्नो सीदति। विष्णुवष्टकमिदं पुण्यं योगिनां प्रीतिवर्धनं यः पठेत् परया प्रीत्या स गच्छेद् विष्णुसाम्यताम्। एतत् पुण्यं पापहरं धन्यं दुःस्वप्ननाशनं पठतां शृण्वतां चैव विष्णोर्माहात्म्यमुत्तमम्। अथ श्री गुरु अष्टकम्। अज्ञाननाशकं वन्द्यं पूज्यपादसरोरुहं मोक्षदं ज्ञानदातारं प्रणमामि गुरुं परं। संसारसागरात् शीघ्रम् उद्धर्तुम् आगतं प्रभुं शिष्याय ज्ञानदं पूज्यं प्रणमामि गुरुं परं। कैवल्यज्ञानमूर्तिश्च तत्त्वमस्यादिवाक्यदं मोक्षार्थपरमाधारं प्रणमामि गुरुं परम्। आज्ञाचक्रे स्थितं नित्यं द्विदलं रक्तवर्णकं द्व्यक्षरं हंसरूपाख्यं प्रणमामि गुरुं परम्। ब्रह्मा विष्णुश्च रुद्रश्च गुरुरेव न संशयः सच्चिदानन्दरूपं त्वां प्रणमामि गुरुं परम्। असाररूपसंसारात् उद्धृत्य परमं पदं तत्त्वदं ब्रह्मरूपं त्वां प्रणमामि गुरुं परम्। कुलालचक्रवन्नित्यं भ्रमन्ति च सदा जनाः नौरिवतारकं तेषां प्रणमामि गुरुं परम्। हे गुरो परमानन्द परमं पददर्शनं कर्तुमिच्छामि तत्त्वज्ञ प्रणमामि गुरुं परम्। गुरुवष्टकमिदं स्तोत्रं ये पठन्ति नरः सदा ते नराः गुरुशिक्षातः गच्छन्ति परमं पदम्। अथ श्री जगन्नाथ कवचम्। विन्यस्य व्यापकं सर्वैर्न्यासं कुर्यात् समाहितः प्राणायामत्रयं कुर्यान् मूलेन पञ्चविंशतिं बध्नीयात् कवचं दिव्यं सर्वपापापनोदनं। पूर्वे मां पातु गोविन्दो वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु ऋषिकेशस्तथोत्तरे आग्नेयां नरसिंहस्तु नैरृत्यां मधुसूदनः वायव्यां श्रीधरः पातु ऐशान्यां च गदाधरः ऊर्ध्वं त्रिविक्रमः पातु अधो वाराहरूपधृक् सर्वत्र पातु मां देवः शङ्खचक्रगदाधरः नारायणो मनः पातु चैतन्यं गरुडध्वजः पातु मे बुद्ध्यहङ्कारौ त्रिगुणात्मा जनार्दनः इन्द्रियाणि सदा पातु दैत्यवर्गनिकृन्तनः एवं बद्ध्वा च कवचं निष्पापो जायते पुमान् षोडशैरुपचारैश्च मनसा कल्पितैर्नरः
श्रीनारायणार्पणमस्तु। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्भोधिम् आपद्बान्धवमच्युताम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री विष्णु अष्टकम्। ब्रह्मन् अपारे संसारे रागादिव्याप्तमानसः शब्दादिलुब्धपुरुषः किं कुर्वन्नावसीदति। श्रीशौनक उवाच स्वे महिम्नि स्थितं देवम् अप्रमेयमजं विभुं शोकमोहविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। प्रमाणमतिगं ब्रह्म वेदान्तेषु प्रकाशितम् आद्यं पुरुषमीशानं विष्णुं ध्यायन्नसीदति। अमृतं साधनं साध्यं यं पश्यन्ति मनीषिणः ज्ञेयाख्यं परमात्मानं विष्णुं ध्यायन्नसीदति। अशनाद्यैरसंस्पृष्टं सेवितं योगिभिः सदा सर्वदोषविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। क्षराक्षरविनिर्मुक्तं जन्ममृत्युविवर्जितम् अभयं सत्यसङ्कल्पं विष्णुं ध्यायन्नसीदति। अतुल्यसखधर्माणं व्योमदेहं सनातनं धर्माधर्मविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। व्यासाद्यैर्मुनिभिः सिद्धैः ध्यानयोगपरायणैः अर्चितं भावकुसुमैः विष्णुं ध्यायन्नसीदति। विष्णुवष्टकमिदं पुण्यं योगिनां प्रीतिवर्धनं यः पठेत् परया प्रीत्या स गच्छेद् विष्णुसाम्यताम्। एतत् पुण्यं पापहरं धन्यं दुःस्वप्ननाशनं पठतां शृण्वतां चैव विष्णोर्माहात्म्यमुत्तमम्। अथ श्री गुरु अष्टकम्। अज्ञाननाशकं वन्द्यं पूज्यपादसरोरुहं मोक्षदं ज्ञानदातारं
प्रणमामि गुरुं परं संसारसागरात् शीघ्रम् उद्धर्तुम् आगतं प्रभुं शिष्याय ज्ञानदं पूज्यं प्रणमामि गुरुं परं कैवल्यज्ञानमूर्तिश्च तत्त्वमस्यादिवाक्यदं मोक्षार्थपरमाधारं प्रणमामि गुरुं परम् आज्ञाचक्रे स्थितं नित्यं द्विदलं रक्तवर्णकं द्व्यक्षरं हंसरूपाख्यं प्रणमामि गुरुं परं ब्रह्मा विष्णुश्च रुद्रश्च गुरुरेव न संशयः सच्चिदानन्दरूपं त्वां प्रणमामि गुरुं परम् असाररूपसंसारात् उद्धृत्य परमं पदं तत्त्वदं ब्रह्मरूपं त्वां प्रणमामि गुरुं परं कुलालचक्रवन्नित्यं भ्रमन्ति च सदा जनाः नौरिवतारकं तेषां प्रणमामि गुरुं परं हे गुरो परमानन्द परमं पददर्शनं कर्तुमिच्छामि तत्त्वज्ञ प्रणमामि गुरुं परं गुरुवष्टकमिदं स्तोत्रं ये पठन्ति नरः सदा ते नराः गुरुशिक्षातः गच्छन्ति परमं पदम्। अथ श्री जगन्नाथ कवचम् विन्यस्य व्यापकं सर्वैर्न्यासं कुर्यात् समाहितः प्राणायामत्रयं कुर्यान् मूलेन पञ्चविंशतिं बध्नीयात् कवचं दिव्यं सर्वपापापनोदनं पूर्वे मां पातु गोविन्दो वारिजाक्षस्तु दक्षिणे प्रद्युम्नः पश्चिमे पातु ऋषिकेशस्तथोत्तरे आग्नेयां नरसिंहस्तु नैररित्यां मधुसूदनः वायव्यां श्रीधरः पातु ऐशान्यां च गदाधरः ऊर्ध्वं त्रिविक्रमः पातु अधो वाराहरूपधृक् सर्वत्र पातु मां देवः शङ्खचक्रगदाधरः नारायणो मनः पातु चैतन्यं गरुडध्वजः पातु मे बुद्ध्यहङ्कारौ त्रिगुणात्मा जनार्दनः इन्द्रियाणि सदा पातु दैत्यवर्गनिकृन्तनः एवं बद्ध्वा च कवचं निष्पापो जायते पुमान् षोडशैरुपचारैश्च मनसा कल्पितैर्नरः श्रीनारायणार्पणमस्तु। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे अपारकरुणाम्भोधिम् आपद्बान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितां
अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। अथ श्री विष्णु अष्टकम्। ब्रह्मन् अपारे संसारे रागादिव्याप्तमानसः शब्दादिलुब्धपुरुषः किं कुर्वन्नावसीदति। श्रीशौनक उवाच स्वे महिम्नि स्थितं देवम् अप्रमेयमजं विभुं शोकमोहविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। प्रमाणमतिगं ब्रह्म वेदान्तेषु प्रकाशितम् आद्यं पुरुषमीशानं विष्णुं ध्यायन्नसीदति। अमृतं साधनं साध्यं यं पश्यन्ति मनीषिणः ज्ञेयाख्यं परमात्मानं विष्णुं ध्यायन्नसीदति। अशनाद्यैरसंस्पृष्टं सेवितं योगिभिः सदा सर्वदोषविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। क्षराक्षरविनिर्मुक्तं जन्ममृत्युविवर्जितम् अभयं सत्यसङ्कल्पं विष्णुं ध्यायन्नसीदति। अतुल्यसखधर्माणं व्योमदेहं सनातनं धर्माधर्मविनिर्मुक्तं विष्णुं ध्यायन्नसीदति। व्यासाद्यैर्मुनिभिः सिद्धैः ध्यानयोगपरायणैः अर्चितं भावकुसुमैः विष्णुं ध्यायन्नसीदति। विष्णुवष्टकमिदं पुण्यं योगिनां प्रीतिवर्धनं यः पठेत् परया प्रीत्या स गच्छेद् विष्णुसाम्यताम्। एतत् पुण्यं पापहरं धन्यं दुःस्वप्ननाशनं पठतां शृण्वतां चैव विष्णोर्माहात्म्यमुत्तमम्। अथ श्री गुरु अष्टकम्। अज्ञाननाशकं वन्द्यं पूज्यपादसरोरुहं मोक्षदं ज्ञानदातारं प्रणमामि गुरुं परं। संसारसागरात् शीघ्रम् उद्धर्तुम् आगतं प्रभुं शिष्याय ज्ञानदं पूज्यं प्रणमामि गुरुं परं। कैवल्यज्ञानमूर्तिश्च तत्त्वमस्यादिवाक्यदं मोक्षार्थपरमाधारं प्रणमामि गुरुं परम्। आज्ञाचक्रे स्थितं नित्यं द्विदलं रक्तवर्णकं द्व्यक्षरं हंसरूपाख्यं प्रणमामि गुरुं परम्। ब्रह्मा विष्णुश्च रुद्रश्च गुरुरेव न संशयः सच्चिदानन्दरूपं त्वां प्रणमामि गुरुं परम्। असाररूपसंसारात् उद्धृत्य परमं पदं तत्त्वदं ब्रह्मरूपं त्वां प्रणमामि गुरुं परम्। कुलालचक्रवन्नित्यं भ्रमन्ति च सदा जनाः नौरिवतारकं तेषां प्रणमामि गुरुं परम्। हे गुरो परमानन्द परमं पददर्शनं कर्तुमिच्छामि तत्त्वज्ञ प्रणमामि गुरुं परम्। गुरुवष्टकमिदं स्तोत्रं ये पठन्ति नरः सदा ते नराः गुरुशिक्षातः गच्छन्ति परमं पदम्।
अथ श्री जगन्नाथ कवचम्। विन्यस्य व्यापकं सर्वैर्न्यासं कुर्यात् समाहितः। प्राणायामत्रयं कुर्यान् मूलेन पञ्चविंशतिं। बध्नीयात् कवचं दिव्यं सर्वपापापनोदनम्। पूर्वे मां पातु गोविन्दो वारिजाक्षस्तु दक्षिणे। प्रद्युम्नः पश्चिमे पातु ऋषिकेशस्तथोत्तरे। आग्नेयां नरसिंहस्तु नैरृत्यां मधुसूदनः। वायव्यां श्रीधरः पातु ऐशान्यां च गदाधरः। ऊर्ध्वं त्रिविक्रमः पातु अधो वाराहरूपधृक्। सर्वत्र पातु मां देवः शङ्खचक्रगदाधरः। नारायणो मनः पातु चैतन्यं गरुडध्वजः। पातु मे बुद्ध्यहङ्कारौ त्रिगुणात्मा जनार्दनः। इन्द्रियाणि सदा पातु दैत्यवर्गनिकृन्तनः। एवं बद्ध्वा च कवचं निष्पापो जायते पुमान्। षोडशैरुपचारैश्च मनसा कल्पितैर्नरः। श्रीनारायणार्पणमस्तु।